सर्वेभ्यः अष्टाध्यायी कक्षार्थं स्वागतम्। येनाक्षरसमां राजमधिगम्यमहेश्वरात् कृत्स्नं व्याकरणं प्रवृत्तं तस्मै पाणिनये नमः। येन धौता गिरः सां विमलैः शब्दवारिभिः तमश्चाज्ञानदं विपुलं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ तृतीयोऽध्यायः द्वितीयः पादः. Today we'll have the teaching session first. स्नेहा अस्ति वा? स्नेहा अस्ति। विहान अन्येष्वपि दृश्यते अन्येष्वपि दृश्यते अन्येष्वपि दृश्यते निष्ठा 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 सुयजोर्मनिप् सुयजोर्ङ्वनिप् सुयजोर्ङ्वनिप् जीर्यते रतृन् जीर्यते रत्रन् जीर्यते रत्रन् छन्दसि लिट् छन्दसि लिट् छन्दसि लिट् लिटः कानज्वा लिटः कानज्वा लिटः कानज्वा क्वसुश्च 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 भाषायां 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 तदवसश्रुवः सदवसश्रुवः सदवसश्रुवः उपेयिवान् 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 अनाश्वान् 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 अनूचानश्च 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 लुङ् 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 अनद्यतनेलम् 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 अभिज्ञावचने लृट् अभिज्ञावचने लृट् अभिज्ञावचने लृट् नयति न यदि न यदि विभाषा साकाङ्क्षे विभाषा साकाङ्क्षे विभाषा साकाङ्क्षे परोक्षे लिट् परोक्षे लिट् परोक्षे लिट् हशश्वतोर्लङ् च हशश्वतोर्लङ् च हशश्वतोर्लङ् च प्रश्ने चासन्नकाले प्रश्ने चासन्नकाले प्रश्ने चासन्नकाले लट्स्मे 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 अपरोक्षे च अपरोक्षे च अपरोक्षे च ननौ पृष्ठप्रतिवचने ननौ पृष्ठप्रतिवचने ननौ पृष्ठप्रतिवचने नन्वोर्विभाषा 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 पुरिलुङ् चास्मे पुरिलुङ् चास्मे पुरिलुङ् चास्मे वर्तमाने लट् वर्तमाने लट् वर्तमाने लट् लटः शतृशा नचौ लटः शतृशा नचौ लटः शतृशा नचौ अप्रथमा समानाधिकरणे अप्रथमा समानाधिकरणे अप्रथमा समानाधिकरणे लटः शतृशा नचावप्रथमा समानाधिकरणे लटः शतृशा न चावप्रथमा समानाधिकरणे
लटश्च त्रिशानुचाव प्रथम समानाधिकरणे संबोधने च लक्षणहेत्वोः क्रियायाः लक्षणहेत्वोः तौ सत् तौ सत् पुंयजोशानन् ताच्छील्यवयोवचन ताच्छील्यवयोवचन शक्तिषु चानश इङ्धार्योः शत्रकृच्छ्रिणि द्विषो मित्रे सुयोजन्यसंयोगे अर्हः प्रशंसायाम् आक्वेस्तच्छील श्रूयते वा? इदानीं श्रूयते। Sir, there is a echo when तद्धर्म you are chanting. तत्साधुकारिषु तद्धर्म तत्साधुकारिषु अन्येभ्यः अपि एको अस्ति वा? किञ्चित् महोदय सम्यक् श्रूयते महोदय। मम मैक् मध्ये कापि समस्या नास्ति। किञ्चित् श्रूयते महोदय। अत्र कापि समस्या नास्ति। भवतः ध्वनिः द्विवारं श्रूयते महोदय। भवताम् एतन्मध्ये किमपि अस्ति वा पश्यन्तु। सम्यक् अस्ति अत्र महोदय। सम्यक् अस्ति। Vihan's we can hear very clearly, but yours there is an echo. No, I can hear him. I can hear you. I can also hear very clearly. No, Sir, it's I very can clear. also. Yeah, Oh, it's clear. okay. It's clear. अस्तु पश्यामः। तृन् अलङ्कृङ् निराकृङ् प्रजनोत्पचोत्पत उन्मदरुच्यपत्र उन्मदरुच्यपत्रप वृतु वृधु सहचर इष्णुच
अलङ्कृञ्ञिराकृन् प्रजनोत्पचोत्पतोन्मद अलङ्कृन्निराकृन् प्रजनोत्पचोत्पतोन्मद अलङ्कृन्निराकृन् प्रजनोत्पचोत्पतोन्मद रुच्यपत्रपवृतु सहचर इष्णुच रुच्यपत्रपवृतु वृधु सहचर इष्णु च रुच्यपत्रपवृतु वृधु सहचर इष्णु च नेश्छन्दसि नेश्छन्दसि भुवश्च भुवश्च ग्लाजिस्थश्चक्स्नुः ग्लाजिस्थश्चक्स्नुः त्रसिगृधिधृशिक्षिपेः क्नुः त्रसिगृधिदृशिक्षिपेः क्नुः शमित्यष्टाभ्यो घिनुन् शमित्यष्टाभ्यो घिनुन् सम्पृजानुरुधान्यमान्यस सम्प्रचानुरुधान्यमान्यस परिसृसंसृज परिदेवि संज्वर परिसृसंसृज परिदेवि संज्वर परिक्षिप परिरट परिवद परिक्षिप परिरट परिवद परिदह परिमुह दुषद्विषद्रुहदुह परिदाह परिमुष दुहद्विषद्रुह परिदाह परिमुष परिमुह परिदाह परिदाह परिमुह दुषद्विषद्रुह परिदाह परिमुह दुषद्विषद्रुह परिवद परिवद पर्यन्तं पूर्वं पाठितम् इदानीं परिदह दह परिदुह परिदह परिमुह दुषद्विषद्रुह दुह पर्यन्तं वदन्नस्मि सम्यक् शृणोतु परिदह परिमुह दुषद्विषद्रुह दुह परिदाह परिमुह दुषद्विषद्रुह दुह परिदाह परिमुह दुषद्विषद्रुह दुह युजा क्रीड विविच युजा क्रीड विविच त्यज रज भजाति चर त्यज रज भजाति चर अपचरामुषाभ्याहनश्च अपचरामुषाभ्याहनश्च सम्पृचानुरुधान्यमान्यस परिसृसंसृज परिदेवि संज्वर परिक्षिप परिरट परिवद परिदह सम्प्रचानुरुधान्यमान्यस परिसृसंसृज परिदेवि संज्वर परिक्षिप परिरट परिवद परिदह सम्प्रचानुरुधान्यमान्यस परिसृसंसृज परिदेवि संज्वर परिक्षिप परिरट परिवद परिदह परिमुह दुषद्विषद्रुह दुह युजा क्रीड विविच त्यज रज भजाति चरापचरामुषाभ्याहनश्च परिमुह दुषद्विषद्रुह दुह युजा क्रीड विविच त्यज रज भजाति चरापचरा
प्राप्याहश्च परिमुहदुषद्विषद्रुहदुहयुजा क्रीड विविच त्यज रज भज तिचरापचरांशाभ्याहनश्च वौकशलसकत्थस्रम्भः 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 अपेचलशः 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 प्रेलपसृ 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 द्रुमथवदवसः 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 निन्दहिंसक्लिशखाद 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 विनाशपरिक्षिपपरिरट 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 परिवादिव्याभाषासूयोऽपुञ् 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 देवकृशोश्चोपसर्गे देवि कृशोश्चोपसर्गे देवि कृशोश्चोपसर्गे चलनशब्दार्थात् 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 अकर्मकाद्युच् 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 अनुदात्ते तश्च हलादेः अनुदात्ते तश्च हलादेः अनुदात्ते तश्च हलादेः जुचङ्क्रम्य दन्द्रम्य जुचङ्क्रम्य दन्द्रम्य जुचङ्क्रम्य दन्द्रम्य सृगृधिज्वलशुच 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 लशपथपदः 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 क्रुधमण्डार्थेभ्यश्च कृधमण्डार्थेभ्यश्च कृधमण्डार्थेभ्यश्च नयः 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 सूददीपदीक्षश्च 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 लशपथपदस्था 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 भूवृषहनकम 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 गमश्रुभ्य उपञ् गमश्रुभ्य उकन् गमश्रुभ्य उकन् जल्पभिक्षकुट्ट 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 लुण्टवृङशाकन् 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 प्रजोरिनिः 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 जिदृक्षिविश्रीण्वमाव्यथ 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 अभ्यमपरिभूप्रसूभ्यश्च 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 स्पृहि गृहीपतिदयि स्पृहि गृहीपतिदयि स्पृहि गृहीपतिदयि निद्रातन्द्राश्रद्धाभ्य आलुच
निद्रा तन्द्रा श्रद्धाभ्य आलुच निद्रा तन्द्रा श्रद्धाभ्य आलुच दाधेट्सि शदसदोरुः दाधेट्सि शदसदोरुः दाधेट्सि शदसदोरुः सृघस्यतः मरच सृघस्यदः मरच सृघस्यदः मरच भञ्जभासमिदो घुरच भञ्जभासमिदो घुरच भञ्जभासमिदो घुरच विधिभिदिच्छिदेः पुरच विधिभिदिच्छिदेः पुरच विधिभिदिच्छिदेः पुरच इण्णश्जिसर्तिभ्यः क्वरप् इन्नश्जिसर्तिभ्यः क्वरप् इन्नश्जिसर्तिभ्यः क्वरप् गत्वरश्च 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 जागरूकः जागुरूकः जागुरूकः जागर जागु जागरूकः जागुरूकः जागुरूकः यजजपदशाञ्यः यजजपदशाञ्यङः यजजपदशाञ्यङः नमिकम्पिस्म्यजस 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 कामहिंसदीपोरः कमहिंसदीपोरः कमहिंसदीपोरः सनाशंसभिक्षउः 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 बिन्दुरिच्छुः विन्दुरिच्छुः विन्दुरिच्छुः क्याच्छन्दसि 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 आदृगमहनजनः आदृगमहनजनः दृगमहनजनः किकिनौ लिट्च किकिनौ लिच्च किकिनौ लिच्च स्वपितृशोर्नजिङ् स्वपितृशोर्नजिन् स्वपितृशोर्नजिन् श्रीवन्द्योरारुः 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 धियः कृक्लुकनौ भियः कृक्लुकनौ भियः कृक्लुकनौ हेषभासपिसकसोपरच स्थेषभासपिसकसोवरच स्थेषभासपिसकसोवरच यश्च यङः यश्च यङः यश्च यङः राजभासधुर्विद्युतो विद्युत भ्राजभासधुर्विद्युत भ्राजभासदुर्विद्युत ऊर्जिपृजुग्रावस्तुवः क्विप् ऊर्जिपृजुग्रावस्तुवः क्विप् ऊर्जिपृजुग्रावस्तुवः क्विप् अन्येभ्योऽपि दृश्यते अन्येभ्योऽपि दृश्यते अन्येभ्योऽपि दृश्यते भुवः संज्ञान्तरयोः भुवः संज्ञान्तरयोः भुवः संज्ञान्तरयोः विप्रसंख्योट्वसंज्ञायाम् विप्रसंभ्योड्वसंज्ञायाम् विप्रसंभ्योड्वसंज्ञायाम् धः कर्मणिष्ट्रन् धः कर्मणिष्ट्रन् धः कर्मणिष्ट्रन्
धाम्नीशसयुयुज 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 तुतुदसिसि च स्तुतुदसिसि च स्तुतुदसिसि च मिहपतदशनः करणे मिहपतदशनः करणे मिहपतदशनः करणे हलसूकरयोः पुवः हलसूकरयोः पुवः हलसूकरयोः पुवः अर्तिलूथूसु अर्तिलूधूषु अर्तिलूधूषु अनसहचर इत्रः हनसहचर इत्रः हनसहचर इत्रः पुवः संज्ञायाम् पुवः संज्ञायाम् पुवः संज्ञायाम् कर्तरिचर्षिदेवतयोः कर्तरि चर्षिदेवतयोः कर्तरि चर्षिदेवतयोः नीतः तः नीतः तः नीतः तः मतिबुद्धिपूजार्थेभ्यश्च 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 कर्मणि दिवा सर्व कर्मणि दिवापुः सर्व कर्मणि दिवापुः सर्व सत्सु बहुलम् अन्येष्वपि सत्सु बहुलमन्येष्वपि सत्सु बहुलमन्येष्वपि नन्वोषमिति भञ्जभास नन्वोषमिति भञ्जभास नन्वोषमिति भञ्जभास धः कर्मण्यष्टौ धः कर्मण्यष्टौ धः कर्मण्यष्टौ इति पाणिनीयसूत्रपाठे तृतीयाध्याये द्वितीयः पादः इति पाणिनीयसूत्रपाठे तृतीयाध्याये द्वितीयः पादः इति पाणिनीयसूत्रपाठे तृतीयाध्याये द्वितीयः पादः Now, those who would like to practice the second pada, kindly raise your hand. Hemati. नमस्ते महोदय। अथ पाणिनीयसूत्रपाठे तृतीयाध्याये द्वितीयः पादः कर्मण्यण् ह्वावामश्च आतोनुपसर्गे कः सुपिस्तः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः समिख्यः स्क्रोल् करोति वा? समिख्यः गापोष्टक हरतेरनुद्यमने गापोष्टक हरतेरनुद्यमने च वयसि च आङ्गिताच्छील्ये अर्हः स्तम्भकर्णयो रमिजपोः शमिधातो संज्ञायाम् अधिकरणे शेतेः चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि क्रियो हेतुताच्छील्यानुलोम्येषु idamapi patami mahodaya 21 also just because it's a big one. Diva vibha nisha prabha bhaskara anta ananta adi bahunandi kim
किम लिपि लिबि बलि भक्ति कर्तृचित् scroll karoti va, it is getting blocked. बलि भक्ति कर्तृ चित्र क्षेत्र संज्ञा जंगा बाहु हर्यत धनु ररुषु. धन्यवादः महोदय. धन्यवादः. धन्यवादः. अपराजिता. कर्मणि भृतौ न शब्दश्लोककलहः 21. दिवा विभानिशा प्रभाभास्कारान्तानन्तादिबहुनान्दी किं लिपि लिबि बलि भक्ति कर्तृचित्र क्षेत्र संख्या जङ्घा बाह्वहर्यत्तद्धनुररुषु कर्मणि भृतौ न शब्दश्लोककलह गाथा वैरचाटु सूत्रमन्त्रपदेषु स्तम्भशकृतोरिन् हरतेर्धृतिनाथयोः पशौ फले ग्रहिरात्मं हरिश्च छन्दसि वनसनरक्षिमथाम् एजेःखशिर् नासिकास्तनयोर्ध्माधेटोः नाडीमुष्ट्योश्च उदिकूले रुजिवहोः वहाभ्रेलिहः परिमाणे पचः मितनखे च विध्वरुषोऽस्तुदः असूर्यललाटयोर्दृशितपोः उग्रं पश्येरं मदपाणिन्धमाश्च प्रियवशे वदः खच दुषत्परयोस्तापेः वाचि यमो व्रते पूः सर्वयोर्दारिसहोः सर्वकूलाभ्रग. अस्तु. आरम्भतः पठामि वा? अथ तृतीयाध्यायस्य द्वितीयः पादः कर्मण्यन् ह्वावामश्च आतोनुपसर्गेकः सुपिष्टः धुन्दशोकयोः परिमृजापनुदोः प्रेधान्यः समीक्ष्यः घापोष्टक हरतेरनुद्यमने च वयसी च आङ्गिताच्छील्ये अर्हः स्तम्भकर्मण्योरमिजपोः शमिधातो संज्ञायाम् अधिकरणे शेतेः चरेष्ठः भिक्षासेनाददायेषु च भिक्षासेनादायेषु च पुरोग्रथोग्रेषु सर्तेः पूर्वे कर्तरि कृणो हेतुताच्छील्यानुलोम्येषु. एतदपि वदामि वा? दिवा विभा निशा प्रभा भासकारान्तानन्दादि बहु नादि किं लिपि लिभि भलि भक्ति कर्तृचित्र क्षेत्र संख्या जंगा बाह्व हरयत्तद्धनुरुक्षुषु कर्मणि धन्यवाद महोदय. नमस्कार. दिवा विभा निशा प्रभा भास्करान्तानन्तादि बहुनान्ति. It is not Bhaskara. It is Bhaskara. भास्करानन्तादि बहुनान्ति भास्करान्ता अनन्तादि बहुनान्ति किं लिपि लिबि बलि भक्ति कर्तृचित्र क्षेत्र संख्या जंगा बाहु अहस् यत्तत् धनुषरुषुः
कर्मणि भृतौ धनुररुषु कर्मणि भृतौ न शब्दश्लोक कलह गाथा वैरचाटु सूत्र मंत्रपदेषु स्तंभशकृतोरिन् हरतेर्धृतिनाथयोः पशौ फले ग्रहिरात्मं भरिश्च छन्दसि वनसन रक्षिमथाम् एजेः खश धर्माधेटोः नाडिमुष्ट्योश्च उदिकूले रुजिवहोः वहाभ्रे लिहः परिमाणे पचः मितनखे च विध्वरुषोस्तुदः असूर्यललाटयोर्दृशितपोः उग्रं पश्येरं मद पाणिन्धमाश्च प्रियवशे वदः खच द्विषत्परयोस्तापेः वाचियमो व्रते पुः सर्वयोर्दारिसहोः सर्वकूलाभ्रकरीशेषु कषः मेघर् ಧನ್ಯವಾದ ಹಿಂಗೆ ಮಾಡ್ಬೇಕು ನೋಡ್ತೀಯಾ ಸಾರು 41 ಭೂಸರ್ವಯೋರ್ದಾರಿಹಸೋಃ दारिसहोः सर्वकूलाभ्रकरिषेषु कषः मेघर्तिभयेषु क्रियः क्षेमप्रियद्रण च अशितेः भुवः करणभावयोः संज्ञानं भृतृवृजिधारिसहितपिदमः गमश्च अन्त्यात्यन्तध्वधूर पारसर्वान्तदेषुडः सर्वानन्तेषुडः आशिषिहनः अपेक्लेशतमसोः कुमारशीर्षयोर्निनिः लक्ष्मणे जायापत्योष्टक अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनी आड्यासुभगस्थूलपलितनग्नाग्ध प्रियेषु च्यर्थेष्वच्वौ क्रियः करणे क्षुन् कर्तरि भुवि खिष्णुः कयौ स्पृशोन्नुदके क्विन्
ऋत्विग्धघ्रसदि गुष्णगञ्चु युजिकृञ्चाञ्च इत्यदादिषु दशोऽनलोचने दृशो नालोचने कञ् च अलम् इतोपि सम्यक् अभ्यासः करणीयः शास्त्रे अभ्यासं कृत्वा आगच्छतु next anyone else would like to chant kindly raise your hand Subhalakshmi ನಮಸ್ಕಾರः ಆಚಾರ್ಯ. ನಮಸ್ಕಾರ सत्सु द्विषद्रुह युज विदभिदच्छिद नीराजामुपसर्गे पिक्विप् भजोण्विः छन्दसि सहः वहश्च कव्यपुरीष्येषुण्युट् हव्येनन्तः पादं जनसनखनक्रमगमो विट् अदो नन्ने क्रव्ये च दुहः कब्घश्च मन्त्रे श्वेतवहोक्थशस्पुरोडाशोऽन्विन् अवे यजः विजुपेच्छन्दसि आतो मनिन्क्वनिप् वनिपश्च आतो मनिन्क्वनिप् वनिपश्च अन्येभ्योऽपि दृश्यन्ते क्विप् च स्तः कच सुप्यजातौ निनिस्ताच्छील्ये कर्तर्युपमाने व्रते बहुलमाभीक्ष्ण्ये मनः आत्ममाने खश्च. धन्यवादः महोदय. सुब्बराव महोदय नमस्कार महोदय. नमस्कारः 61 sir 81 if you want to tell it no problem sir. From 81 can I tell? yes 81 okay. बहुलमाभीक्ष्ण्ये मनः आत्ममाने कश्च भूते करणे यजः कर्मणि हनः ब्रह्म भ्रूणवृत्रेषु क्विपु बहुलं छन्दसि सुकर्म पाप मंत्र पुण्येषु क्रियः सोमे सुयः अग्नौ चेह कर्मण्यज्ञख्यायां कर्मणि निविक्रियः दृशे क्वनिपु स्क्रीन तोड़ो स्क्रीन कर्मणि निविक्रियः दृशे क्वनिपु राजनि युधि क्रियः सहे च सप्तम्यां जनेर्दः पंचम्यामजातौ उपसर्गे च संज्ञायाम् अनौ कर्मणि अन्येष्वपि दृश्यते निष्ठा. थोड़ा स्क्रीन ऊपर करना सर. अलम ओके सर. थैंक यू सर. धन्यवाद. नमस्कार. सुजाता नमस्ते महोदय. अथ पाणिनीयसूत्रपाठे तृतीयाध्याये द्वितीयः पादः कर्मण्यण् ह्वावामश्च आतोनुपसर्गेकः सुपिस्थः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः समिक्यः गापोष्ठक हरतेरनुद्यमने च वयसि च आङिताच्छील्ये अर्हः स्तम्भकर्णयो रमिजपोः शमिधातोः संज्ञायाम् अधिकरणे शेतेः चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि क्रियो हेतुताच्छील्यानुलोम्येषु
दिवा विभा निशा प्रभा भास्कारान्तानन्तादिबहुनान्ति किं लिपि लिपि बलिभक्तिकर्तृचित्रक्षेत्रसङ्ख्या जङ्ग्वा बाह्वहर्यथत् धनुररुषु कर्मणि भृतौ न शब्दश्लोककलहगाथा वैर Alam. धन्यवाद Next. Narayana Shri. Raise your hand. श्रूयते किन्तु महोदय ते प्रथमपादमेव कण्ठस्थं कृतवन्तः द्वितीयपादं न। अस्तु दृष्ट्वा वक्तुं शक्यते, चिन्ता नास्ति। अस्तु। कुत्रतः महोदय? कुतः? 21. दिवा विभा निशा प्रभा भास्कारान्तानन्तादि बहुनान्दी किं लिपि लिपि बलि भक्ति कर्तृचित्रक्षेत्र संख्या जङ्घा धनुष्वरुषु कर्मणि भृतौ न शब्दश्लोककलहगाथा वैरचाटुसूत्रमन्त्रपदेषु स्तम्भशकृतोरिन् हरतेर्दुति नाथयोः पशौ फले ग्रहिरात्मभिरिः किं महोदय? फले ग्रहिरात्मम्भरिश्च फले ग्रहिरात्मं भरिश्च छन्दसि वनसन रक्षिमथां किञ्चित् तथा गच्छति। एजे खश नासिकास्तनयोर्ध्माधेटोः नाडीमुष्ट्योश्च आदिकुलेरुजिबहोः उदिकुलेरुजिबहोः वहाभ्रे लिहः वहाभ्रे नारायण कुतः महोदय? परिमाणे पचः मितनखे च विद्वरुषोस्तुदः ऋषितपोः उग्रं पश्येरम्मदपाणिन्धमाश्च प्रियवशे वदः खच्च द्विषत्परयोस्तपेः तापेः विचि वाचियमो व्रते पुः पुस्सर्वयोर्दरि तारिसहोः पूस्सर्वयोर्दारिसहोः सर्वकूलाभ्रकरीशेषु कषः
मेघार्तिभयेषु प्रियः मेघर्तिभयेषु मेघर्तिभयेषु प्रियः क्षेमप्रियमद्रेण्यच मद्रेञ्च मद्रेञ्च आशिते भुवः करणभावयोः सन्न्यायां भृतृवृजिधारिसहितपिदमः गमश्च अन्तात्यन्ताध्वदूरपारसर्वानन्तेषुडः आशिशिहनः अपे क्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जायापत्योष्टक अमुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनी आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्व्यर्त्येष्वच्वौ क्रियः करणेख्युन् कर्तरि भुवः खिष्णुच् खुक्यौ खुखयौ स्पृशोनुदके क्विन् ऋत्विग्धदृक्स्रग् दिगुष्णिक ऋत्विग्धदृक्सृग्दिगुष्णिग् स्रग् दिगुष्णिग् अंचुयुजि कृञ्चां च ऋत्विग्धदृक्सृग्दिगुष्णिग् अंचुयुजि कृञ्चां च तत्रापि ऋत्विग्दृक्सृग्दिगुष्णिगन्तुयुजिकृञ्चाञ्च ऋत्विग्धदृक्सृग् not srg ऋत्विग्धदृक्सृग्दिगुष्णिगञ्चुयुजि कृञ्चाञ्च तदादिषु दृशो नलोचने कञ्च सत्सुद्विषद्रुहदुहयुज विदभिदच्छिद जनी राजामुपसर्गेऽपि क्विप् छिदजिनी राजा छिद जिनी राजा सत्सुद्विषद्रुहदुहयुज विदभिदच्छिद जिनी राजामुपसर्गेऽपि क्विप् लंका सूर्य नमस्कार 61 ತನಕ 62 दुहयुज विदभिदच्छिद छिदजिनी राजामुपसर्गेऽपि क्विप् भजोन्भिः छन्दसि सह वहश्च कव्यपुरीशपुरीष्येषु युज्य हव्येनन्तपादं जनसनखनक्रमगमो विट्टु अदोनन्ने क्रव्ये च दुहकब्खश्च मन्त्रे श्वेतवहोक्तस्य सपुरोडासन्विन् अवे श्वेतवहोक्तस्य सपुरोडासन्विन् अवे यजः विजुपे छन्दसि अतो मनिन् क्विनिन् वनिन् पश्च अन्येभ्योऽपि दृश्यन्ते पिप्पु च स्तः कच
सुप्यजातौ निनिष्ठाच्छील्ये कर्तर्युपमाने व्रते बहुलमाभीक्ष्णे मनः धन्यवादः। वेंकटरामन महोदय। वेंकटरामन महोदय। नमस्कारः महोदय। कुतः? 81। बहुलमाभिक्षङ्गे मनः आत्ममाने कश्च भूते करणे यजः कर्मणि हनः ब्रह्मभ्रूण वृत्रेषु बहुलं छन्दसि सुकर्म पापमन्त्र पुण्येषु कृञः सोमे न्यूयः अग्नौ चेहे कर्मण्यङ्गन्याख्यायां यज्ञाख्यायां कर्मणि यज्ञयाख्यायां कर्मणि विक्रियः दृशेः राजनी युधि कृञः सहे च सप्तम्यां जनेदः पंचम्या मजातौ उपसर्गे च संज्ञायाम् अनौकर्मणि अन्येष्वपि दृश्यते निष्ठा। धन्यवादः महोदय। एतेन याः कक्षायाः संहारं कुर्मः। अग्रिमकक्षा अग्रिमसप्ताहे भविष्यति। Kindly practice will it come. The second pada is a little tricky. There are many big sutras and basically alliterations. But prasa is wherever there is that prasa, it's a little different, difficult to read and to pronounce. So kindly practice well and come for the next class. सर्वेभ्यः धन्यवादाः। अग्रिमकक्षायां मेलिष्यामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। स्वस्ति प्रजाभ्यः न्याय्येन वाक्येन महीषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। धन्यवादः आचार्य। नमस्कारः महोदय। धन्यवादः महोदय। नमस्कारः। धन्यवादः। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः।